मैं वैद्य मयूर सुराना। आज हम जो चरक पारायण इस श्रृंखला को स्टार्ट कर रहे हैं, तो उसका जो पहला चरण है, पहले 4 अध्याय भेषज चतुष्क जिसका हम पारायण करने जा रहे हैं, उसको किस प्रकार से करना है उसको हम देखेंगे। पूरे श्लोकों का उच्चारण आज मैं करूँगा और प्रोटोकॉल की किस प्रकार से संपुट करना है। पहले आतुर रक्षा स्तोत्र बोलना है विजुअलाइज करते हुए कि हम सभी वैद्यों के रुग्ण ठीक हो रहे हैं, हमारी स्वयं का शरीर जो है वो ठीक हो रहा है। सभी देवताओं को हम आवाहन कर रहे हैं, जो लोग पुरुष साम्य सिद्धांत से कनेक्टेड है उनको हम आवाहन करते हैं उस संपुट में। पहले आतुर रक्षा से, फिर बाद में पारायण करना है और फिर से बाद में आतुर रक्षा बोलकर संपुट को पूर्ण करना है। तो आइए पारायण की शुरुआत करते हैं। पहले मैंने चरक संहिता ली है सटीक, उसको अपने सीने के पास लिया है, दिल के करीब लिया है। आंखें बंद करके अभी आतुर रक्षा स्तोत्र बोल रहा हूँ। कृत्यानां प्रतिघातार्थं तथा रक्षो वयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद्धनुमन्यताम्। नागा पिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याग्नन्तु तान् सदा। पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तु निवासाश्च पान्तु त्वान्ते नमस्कृताः। पान्तु त्वान्मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः। अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यानन्नपानन्ते पर्जन्या अभिरक्षतु। प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षु सूर्यादिशश्रोत्रे चन्द्रमा पातु ते मनः। नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्त्वप्यायन्त्यापो रोमाणि ओषधयस्तथा। आकाशं खानि ते पान्तु देहं तव वसुन्धरा। वैश्वानरश्रः पातु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवौ। एता देहे विशेषेण तव नित्या हि देवताः एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि। इतना कहकर अब हम चरक पारायण को शुरुआत करते हैं। प्रथमोऽध्यायः अथातो दीर्घं जीवितम् अध्यायं व्याख्यास्यामः इति यस्माः भगवान् आत्रेयः। दीर्घं जीवितम् अन्वीक्षन् भरद्वाज उपागमत् इन्द्रम् उग्रतपा बुद्ध्वा शरण्यम् अमरेश्वरम्। ब्रह्मणा हि यथा प्रोक्तम् आयुर्वेदं प्रजापतिः जग्राह निखिले दानव अश्विनौ तु पुनस्ततः। अश्विभ्यां भगवात् शक्राः प्रतिपेदेह केवलम् ऋषिप्रोक्तो भरद्वाजस्तस्मात् शक्रम् उपागमत्। विघ्नभूता यदा रोगा प्रादुर्भूता शरीरिणां तप उपवास अध्ययन ब्रह्मचर्य व्रतायुषां तदा भूतेष्वनुक्रोशं पुरस्कृत्य महर्षयः समेताः पुण्यकर्माणाः पार्श्वे हिमवता शुभे। अंगिराजमदग्निश्च वसिष्ठा कश्यपो भृगुः अत्रेयो गौतमः सांख्य पुलस्त्यो नारदो सिताः अगस्त्यो वामदेवश्च मार्कण्डेयाश्वलायनौ पारीक्षिभिर्भिक्षु अत्रेयो भरद्वाजा कपिञ्जलाः विश्वामित्राश्मरथ्यौ च भार्गवश्च वनो अभिजीत। गार्ग्याः शाण्डिल्यकौण्डिल्यो वार्षिदेवलगालवौ सांकृत्यो वैजवापिश्च कुशिको बादरायणाः बडिशाः शरलोमा च काप्यकात्यायना बुभौ। काङ्कायना कैकशेयो धूम्यो मारीच काश्यपौ शर्कराक्षो हिरण्याक्षो लोकाक्षा पङ्गिरेव च। शौनकाः शाकुन्नेयश्च मैत्रेयो मयिमतायनीः वैखानसा बालखिल्यास्तथा चान्ये महर्षयाः। ब्रह्मज्ञानस्य निधयो दमस्य नियमस्य च तपसस्तेजसा दीप्ता हूयमाना इवाग्नयः। सुखोपविष्टास्ते तत्र पुण्यां चक्रो कथामिमाम्। धर्मार्थकाममोक्षाणाम् आरोग्यं मूलमुत्तमम् रोगास्तसपहर्तारा श्रेयसो जीवितस्य च प्रादुर्भूता मनुष्याणाम् अन्तरायो महानयम् कः स्यात् तेषां शमोपाय इत्युक्त्वा ध्यानमास्थिताः। अथ ते शरणं शक्रं दद्युष्ट्यर्ध्यानचक्षुषा स वक्षति शमोपायं यथावद् अमरप्रभुः। कः सहस्राक्षभवनं गच्छेत् प्रष्टुं शचीपतिम् अहम् अर्थेन युज्येयम् अत्रेति प्रथमं वचः। भरद्वाजो ब्रवीत्तस्माद् ऋषिभिः स नियोजताः स शक्रभवनं गत्वा सुरर्षिगणमध्यकं ददर्श बलहन्तारं दीप्यमानमिवानरं स्वभिगम्य
जयाशिर्भिर्निभिनद्य सुरेश्वरं प्रोवाच विनयाद्धिर्धीमान् ऋषीणां वाक्यम् उत्तमं व्याधयो हि समुत्पन्ना सर्वप्राणी भयङ्कराः तद्ब्रूहि मे शमोपायं यथा वदमर प्रभो तस्मै प्रोवाच भगवान् आयुर्वेदं शतक्रतुः पदैरल्पमतिर्बुद्धा विपुलां परमर्षये हेतुलिङ्गौषज्ञानं स्वस्तातुर्परायणं त्रिसूत्रं शाश्वतं पुण्यं बुभुदेयं पितामहः सोऽनन्तपारं त्रिस्कन्दम् आयुर्वेदं महामतिः यथावदिचरात् सर्वं बुभुदे तन्मना मुनिः तेनायुरमितलेभे भरद्वाजा सुखान्वितं ऋषिभ्यो अन्नधिकं तच्च शशांसा अनवेशयन् ऋषयश्च भरद्वाजा जगृहुस्तं प्रजाहितं दीर्घमायुश्चिकीर्षन्तो वेदं वर्धमानायुषः महर्षयस्ते ददृशुर्यवथावज्ञानचक्षुषा सामान्यञ्च विशेषञ्च गुणान् द्रव्याणि कर्म च समवायञ्च तज्ज्ञात्वा तन्त्रोक्तं विधिमास्थिताः लेविरे परमं शर्म जीवितं चाप्यनित्वरम् अथ मैत्रीपरा पुण्यम् आयुर्वेदं पुनर्वसुः शिष्येभ्यो दत्तवान् षड्भ्याः सर्वभूतानामनुकम्पया अग्निवेशश्च भेलश्च जतुकर्णा पराशराः हरिताक्षरपाणिश्च जगृहुस्तन्मुनिर्वचः बुद्धेर्विशेषस्तत्रासिन्नोपदेशान्तरं मुनेः तन्त्रस्य कर्ता प्रथमम् अग्निवेशो यतोऽभवत् अथ भेलादयश्चक्रः स्वं स्वं तन्त्रं कृतानि च श्रावयाम् आसुरात्रयं सार्षिसङ्गं सुमेधसाः श्रुत्वा सूत्रम् अर्थानाम् ऋषयः पुण्यकर्मणां यथावत् सूत्रितम् इति प्रवृष्टास्ते अनुमेरिरे सर्व एवास्तु वांस्तांश सर्वभूतहितैषुणाः साधुभूतेष्वनुक्रोश इत्युच्चरे ब्रोन्स्ममं तं पुण्यं शुश्रूहा शब्दं दिवि देवर्षयस्ताः सामरः परमर्षीणां श्रुत्वा मुमुदिरे परम् अहो साध्विति निर्घोषो लोकान् स्त्रीन्निवादयत् नभसि स्निग्धगम्भीरो हर्षात् उद्भेरदीरिताः शिवो वायुर्वा सर्वा भाभिरुन्मीलिता दिशाः निपेतु सजलाश्चैव दिव्या कुसुमवृष्टया अथाग्निवेशप्रमुखान् विविशुरु ज्ञानदेवता बुद्धिसिद्धिस्मृतिर्मेधा धृतिकीर्तिक्षमादया तानि चन्नुमतान्येषां तन्त्राणि परमर्षिभिः भवाय भूतसङ्गानां प्रतिष्ठां भुवि लेभिरे हिताहितं सुखं दुःखम् आयुस्तस्य हिताहितं मानञ्च तच्च यत्रोक्तम् आयुर्वेदा स उच्यते शरीरेन्द्रियसत्त्वात्मा संयोगो धारिजीवितं नित्यकश्चन बन्धश्च पर्यायै आयुरुच्यते तस्यायुषा पुण्यतमो वेदो वेदविदं मतः वक्ष्यते यत् मनुष्याणां लोकयोरुभयोर्हितं सर्वदा सर्वभावानां सामान्यं वृद्धिकारणं रासहेतुर्विशेषश्च प्रवृत्तिरुभयस्य तु सामान्यं एकत्वकरण विशेषस्तु पृथकत्वकृत् तुल्यार्थता हि सामान्यं विशेषस्तु विपर्ययाः सत्वम् अथवा शरीरं च त्रयम् एतत् त्रिदण्डवत् लोकस्तिष्ठति संयोगात् तत्र सर्वं प्रतिष्ठितं स पुमान् चेतनं तच्च तच्चाधिकरणं स्मृतं वेदस्य तदर्थं हि वेदोऽयं सम्प्रकाशितः खादिन्यात्मा मनः कालो दिशश्च द्रव्यसङ्ग्रहः सेन्द्रियं चेतनं द्रव्यं निरेन्द्रियम् अचेतनम् सार्थो गुरुवादयो बुद्धि प्रयत्नान्तापरादयः गुणा प्रोक्ता प्रयत्नादि कर्म चेष्टितमुच्यते संवाय पृथग्भावा भूम्यादीनां गुणैर्मतः स नित्यो यत्र हि द्रव्यं न तत्राणियतो गुणः यत्राश्रिता कर्मगुणा कारणं संवायि तत्तद्द्रव्यं संवायितु निश्चेष्टा कारणं गुणाः संयोगे च विभागे च कारणं द्रव्यमाश्रितं कर्तव्यस्य क्रियाकर्म कर्मणान्यदपेक्षते इत्युक्तं कारणं कार्यं धातु साम्यं इह उच्यते धातु साम्य क्रिया चोक्ता तन्त्रशास्त्र प्रयोजनं कालबुद्धीन्द्रियार्थानां योगो मिथ्या न चादि च द्वयाश्रयाणां व्याधीनां त्रिविधो हेतु संग्रहः शरीरं सत्त्वसंज्ञं च व्याधीनामाश्रयो मतः तथा सुखानां योगस्तु सुखानां कारणं समः निर्विकारः परस्त्वात्मा सत्त्वभूत गुणेन्द्रियैः चैतन्ये कारणं नित्यो द्रष्टा पश्यति हि क्रियाः वायुपित्तं कफश्चोक्ता शारीरो दोषसंग्रहः मानसा पुनरुद्दिष्टो रजश्च तम एव च प्रशाम्यत्यौषधैः पूर्वो दैवयुक्तिव्यपाश्रैः मानसो ज्ञानविज्ञानधैर्यस्मृतिसमाधिभिः वृक्षशीतो लघुः सूक्ष्मश्चलो अथ विशदाक्षरः विपरीतगुणैर्द्रव्यैर्मारुता सम्प्रशाम्यति सस्नेहम् उष्णं तीक्ष्णं च द्रवम् अम्लं कसरं कटु विपरीतगुणैः पित्तं द्रव्ये आशु प्रशाम्यति गुरुशीतमृदुस्निग्धमधुरस्थिरपिच्छिलाः श्लेष्मणा प्रशाम्यन्ति विपरीतगुणैर्गुणाः विपरीतगुणैर् देशमात्रा कालोपपादितैः भेषजैर्विनिर्वर्तन्ते विकारा साध्यसम्मताः साधनन्न त्वसाध्यानां व्याधीनाम् उपदिश्यते भूयश्चातो यथा द्रव्यं गुणकर्माणि वक्ष्यते रसनार्थो रसस्तस्य द्रव्यम् आपाक्षितिस्तथा निर्वृत्तौ च विशेषे च प्रत्ययाखादयस्त्रयः
स्वादुरम्लोऽथ लवणा कटुकस्तिक्त एव च कषायश्चेति षटको अयं रसानां सङ्ग्रहः स्मृतः स्वादोम्ललवणा वायुं कषाय स्वादुतिक्तकाः जयन्ति पित्तं श्लेष्माणं कषाय कटुतिक्तकाः कटुम्ललवणः पित्तं स्वादोम्ललवणः कफं कटुतिक्तकषायाश्च कोपयन्ति समीरणं किञ्चित् दोषप्रशमनं किञ्चित् धातु प्रदूषणं स्वस्थव्रतो मतं किञ्चित् त्रिविधं द्रव्यमुच्यते तत्पुनस्त्रिविधं प्रोक्तं जाङ्गम औद्भिदपार्थिवं मधुनि गोरसापित्तं वसा मज्जासृगामिषं पिन्मूत्रचर्मरेतो अस्ति स्नायुशृङ्गनखाखुराः जङ्गमेभ्यः प्रयुज्यन्ते केशा लोमानि रोचनाः सुवर्णं समला पञ्च लोहा ससीकता सुधा मनशीलाले मनयो लवणं गैरिकाञ्जने भौमम् औषधम् उद्दिष्टम् औद्भिदं तु चतुर्विधं वनस्पतिस्तथा विरुद्ध वानस्पत्य औषधीः फलैर्वनस्पतिः पुष्पैर्वानस्पत्या फलैरपि औषधः फलपाकान्ताः प्रदानैर्विरुधा स्मृताः मूलत्वकसारनिर्यासनालस्वरसपल्लवाः क्षाराक्षीरं फलं पुष्पं भस्मतैलानि कण्टकाः पत्राणि शृङ्गाकन्दाश्च प्ररोहात् औद्भिदो गणाः मूलिन्याः षोडशेकोना फलिन्यो विंशतिस्मृतः महास्नेहा च चत्वारा पञ्चैव लवणानि च अष्टौ मूत्राणि साङ्ख्यतान् अष्टावेव पयांसि च शोधनार्थं च षड्वृक्षाः पुनर्वसु निदर्शिताः य एतान् वेत्ति संयुक्तुं विकारेषु स वेदवित् हस्तिदन्ति हैमवती श्यामा त्रिवृद्धोगुडा सप्तला श्वेतनामा च प्रत्यक्षिणी गवाक्षपी ज्योतिष्मती च बिम्बी च क्षणपुष्पी विषाणिका अजगन्धा द्रवन्ती च क्षिरिणी च अत्र षोडशी क्षणपुष्पी च बिम्बी च छरदने हैमवत्यपि श्वेता ज्योतिष्मती च एव योज्या शीर्षविरेचने एकादशावशिष्टा या प्रयोज्यात्या विरेचने इत्युक्ता नामकर्माभ्यां मूलिन्या फलिनी शृणु शङ्किन्यथ विडङ्गानि त्रपुषं मदनानि च धामार्गवम् अथ इक्ष्वाकु जीमूतं कृतवेदनम् आनुपं स्थलजं चैव कृतकं द्विविधं स्मृतं प्रकीर्या चोदकीर्या च प्रत्येक पुष्पा तथा भया अन्तःकूटरपुष्पी च हस्ति पर्ण्याश्च शारदं कम्पिल्लक आरग्वदयो फलं यत्कूटजस्य च धामार्गव इथ इक्ष्वाकुं जीमूतं कृतवेदनं मदनं कुटजं चैव त्रपूषं हस्तिपर्णिनि एतानि वमने च एव योज्यान् अन्यास्थापनेषु च नस्ताप्रच्छदने च एव प्रत्यक् पुष्पापि दीयते दशयानि अवशिष्टानि तान्युक्तानि विरेचने नामकर्मभिरुक्तानि फलानि एकोनविंशतिः सर्पिस्तैलं सामज्जा स्नेहो द्विष्ट चतुर्विधाः पानाभ्यञ्जन बस्त्यर्थ नस्त्यार्थं चैव योगताः स्नेहना जीवनापरण्या बलोपचय वर्धनाः स्नेह हि एते च विहिता वातपित्त कफापः सौवर्चनं सेन्दमं च विडम् औद्भिदम् एव च सामुद्रेण सह एतानि पञ्चस्युर्लवणानि च स्निग्धानि उष्णानि तीक्ष्णानि दीपनियमतमानि च आलेपनार्थे युज्यन्ते स्नेहस्वेदविधौ तदा अधोभाग ऊर्ध्वभागेषु निरुहेषु अनुवासने अभ्यञ्जने भोजनार्थे शिरसश्च विरेचने शस्त्रकर्माणि वर्त्यर्थम् अंजनोत्सादनेषु च अजीर्णानाहयोर्वाते गुल्मे शूले तथोदरे उक्तानि लवणानि निरूर्ध्वमूत्राण्यष्टौ निबोध मे मुख्यानि यानि दिष्टानि सर्वाणि अत्रेय शासने अविमूत्रम् अजामूत्रं गोमूत्रं गाहि सञ्चयत् हस्तिमूत्रमथोष्ट्रस्य हयस्य च खरस्य च उष्णं तीक्ष्णम् अथो रुक्षं कटुकं लवणान्वितं मूत्रमुत्सादने युक्तम् आलेपनेषु च युक्तम् आस्थापने मूत्रं युक्तं चापि विरेचने स्वेदेष्वपि च तद्युक्तम् अनाहेषु गदेषु च उदरेषु अथ च अर्षासु गुल्मी कुष्टिकिलासिषु तदुक्तमुपनाहेषु परिशेके तथैव च दीपनीयं विषग्नं च कृमिघ्नं चोपदिश्यते पाण्डुरोगोपसृष्टानाम् उत्तमं शर्म चोच्यते श्लेष्माणं शमयेत् पीतं मारुतं च अनुलोमयेत् कर्षेत् पित्तम् अधोभागम् इति अस्मिन् गुणसङ्ग्रहः सामान्येन मयोक्तस्तु पृथक्त्वेन प्रवक्ष्यते अभिमूत्रं तिक्तं स्यात् स्निग्धं पित्ताविरोधि च अजं कषाय मधुरं पथ्यं दोषात् निहन्ति च गव्यं समधुरं किञ्चित् दोषघ्नं कृमिकुष्ठनुत्कुण्डुञ्च शमयेत् पीतं सम्यक् दोषोदरे हितम् अर्षशोफुदरघ्नं तु सक्षारं माहिषं सरम् अस्तिकं लवणं मूत्रं हितं तु कृमिकुष्टिनां प्रशस्तं पद्मवीनमूत्र विषश्लेष्मामाशयार्षसां सतिक्तं श्वासकासघ्नम् अर्षोघ्नं च उष्ट्रमुच्यते वाजिनां तिक्तकटुकं कुष्ठव्रणाभिशापहं खरमूत्रम् अपस्मार उन्मादग्रहविनाशनम् इति उक्तानि मूत्राणि यथा सामर्थ्ययोगताः अथ क्षीरणी वक्ष्यन्ते कर्म च येषां गुणाश्रये अविक्षीरम् अजाक्षीरं गोक्षीरं माहिषं चेत् उष्ट्रनामथ नागीनां वढवायाः स्त्रियास्तथा प्रायशो मधुरं स्निग्धं शीतं स्तन्यं पयोमतं प्रीणन् भ्रूणं वृष्यं मेध्यं बल्यं मनस्करं जीवनीयं श्रमहरं श्वासकासनिबर्हणं हन्ति शोणितपित्तं च सन्धानं विहतस्य च सर्वप्राणवतं सात्म्यं शमनं शोधनं तथा तृष्णाघं दीपनीयं च श्रेष्ठं क्षीणशतेषु च पाण्डुरोगमलपित्ते च शोषे गुल्मे तथोदरे अतिसारे ज्वरे दाहे श्वेतौ च विशेषता योनिशुक्रप्रदोषेषु मूत्रेषु
प्रचुरेषु च पुरुषे गृहीते पथ्यं वातपित्तविकारिणां नस्यालेपावगाहेषु वमनस्थापनेषु च विरेचने स्नेहने च पया सर्वत्र युज्यते यथाक्रमं क्षीरगुणानि एकैकस्य पृथक् पृथक् अन्नपानादिके अध्याये भूयो वक्ष्याम् अवशेषताः अथा परेत्रयो वृक्षा पृथक्ये फलमूलिभिः स्तूयार्कश्मन्तकास्तेषाम् इदं कर्म पृथक् पृथक् वमनेश्मन्तकं विद्यां स्नुहि क्षीरं विरेचने क्षीरकर्मस्य विज्ञेयं वमने स विरेचने इमान् स्त्रीन् परान् वृक्षान् आहुरि येषां हितास्त्वचाः पूतिकः कृष्णगन्धा च तिलवकश्च तथा तरुः विरेचने प्रयोक्तव्या पूतिकस्तिलवकस्तथा कृष्णगन्धा परिसर्पे शोथेषु अर्षसु चोच्यते दद्रु विदृतिगण्डेषु कुष्ठेषु अपि अलजेषु च षड्वृक्षाच्छोदनानेतान् अपि विद्याद्विचक्षणाः इत्युक्ता फलमूलिन्या स्नेहाश्च लवणानि च मूत्रं क्षीराणि वृक्षाश्च षडयेदिष्टपयस्त्वचाः ओषधिर्नाम रूपाभ्यां जानते हि यजपावने अविपाश्रय गोपाश्रय ये च अन्ये वनवासिनः न नामज्ञानमात्रेण रूपज्ञानेन वा पुनः ओषधीनां परां प्राप्तिं कश्चित् वेदितुम् अर्हति योगवित्त्वपि अरूपज्ञस्तासां तत्त्वविदुच्यते किं पुनर्यो विजानीयात् औषधिः सर्वथा विषक् योगमासां तु यो विद्यात् देशकालोपादितं पुरुषं वीक्ष्य स ज्ञेयो गुषोत्तमाः यथा विषं यथा शस्त्रं यथा अग्निरश्निर्यथा तथा औषधम् अविज्ञातं विज्ञातम् अमृतं तथा औषधं हि अनभिज्ञातं नाम रूपगुणे स्त्रिभिः विज्ञातं च दुर्युक्तम् विज्ञानञ्चपि दुर्युक्तमनर्थायोपपद्यते योगादपि विषं तीक्ष्णम् उत्तमं भेषजं भवेत् भेषजं चपि दुर्युक्तं तीक्ष्णं सम्पद्यते विषं तस्मात् विषजायुक्तं युक्तिबाह्येन भेषजं धीमता किञ्चिदादेयं जीवित आरोग्यकाङ्क्षिणा कुर्यात् निपतितो मूर्ध्नि सशेषं वासवासिनः सशेषमातुरं कुर्यात् न सशेषम् आतुरं कुर्यात् न तत्त्वज्ञम् अतमौषधं दुःखिताय शयानाय श्रद्धदानाय रोगिणे यो भेषजमविज्ञाय प्राज्ञमाणीं प्रयच्छति त्यक्तधर्मस्य पापस्य मृत्युभूतस्य दुर्मते नरो नरकपतिः स्यात् तस्य सम्भाषणादपि वरम् विषं कथितं ताम्रमेव पितम् अत्यग्निसन्तप्ता भक्षिता वाप्ययो गुणाः न तु श्रुतवतां वेषं बिभ्रता शरणागतान् गुहितम् अन्नं पानं वा वित्तं वा रोगपीडितान् विषबुभुर्षिर्मतिमानता स्वगुणसम्पदि परं प्रयत्नम् आतिष्ठेत् प्राणदास्त्याद्यथा गुणाम् तदेव युक्तं भैषज्यं यत् आरोग्याय कल्पते स चैव विषयां श्रेष्ठो रोगेभ्यो य प्रमोचयेत् सम्यक् प्रयोगं सर्वेषां सिद्धिराख्यातिकर्मणां सिद्धिराख्याति सर्वेश्च गुणैर्युक्तं विषक्तमम् तत्र श्लोकः आयुर्वेदागमो हेतुरागमस्य प्रवर्तनं सूत्रणस्यभ्यनुज्ञानम् आयुर्वेदस्य निर्णयः सम्पूर्णं कारणं कार्यम् आयुर्वेद प्रयोजनं हेतवश्चैव दोषाश्च भेषजं संग्रहेण च रसास प्रत्ययद्रव्यास्त्रिविधो द्रव्यसंग्रहः मूलिन्यश्च फलिन्यश्च स्नेहाश्च लवणानि च मूत्रं क्षीराणि वृक्षाश्च षडये शिरत्वगाश्रयः कर्माणि चैषां सर्वेषां योगा योगगुणागुणा वैद्यापवादो यत्र स्थाः सर्वे च विषजां गुणाः सर्वम् एतत् समाख्यातं पूर्वाध्ये महर्षिणा इति अग्निवेश कृते तंत्रे चरक प्रति संस्कृते सूत्रस्थाने दीर्घञ्जीवित्यो नाम प्रथमोऽध्यायः द्वितीयोऽध्यायः अथा तो अपामार्गतण्डुल्यमध्यायं व्याख्यास्यामः इत्यस्मः भगवान् आत्रेयः अपामार्गस्य बीजानि पिप्पलिर्मरिचानि च बिडङ्गन्यत शीघ्रूणि सर्षपास्तुम्बुरूणि च अजाजिं च जगन्धां च पिलुन्नेलां हरेणुकां पृथ्वीकां सुरसां श्वेतां कुठेरकफनिज्जकौ शीर्षबीजं लशुनं हरिद्रे लवणाद्वयं ज्योतिष्मतीं नागरें च दद्यात् शीर्षविरेचने गौरवे शिरसा शूले पिनसे अर्धापभेदके कृमिव्याधोपस्मारे घ्राणनाशे प्रमोहके मदनं मधुकं निम्बं जीमूतं कृतवेदनं पिप्पलिकुटजिक्षुकुन्यायलां धामार्गवाणि च उपस्थिते श्लेष्मपित्ते व्याध्वामाशयाश्रये वमनार्थं प्रयुञ्चित भिषग्देहमदूषयन् त्रिवृत्तां त्रिफलां दन्तीं नीलिनीं सप्तलां वचं कम्पिल्लकं गवाक्षीं च शिरिणीम् उदकीर्यकं पिलुन्यारवग्धं द्राक्षं द्रवन्तीं निचुलानि च पक्वाशयगते दोषे विरेकार्थं प्रयोजयेत् पाटलां च अग्निमन्थं च बिल्वं शोणाकमेव च काश्मर्यं शालपर्णी च पृष्णिपर्णी निदिग्धिकां बलां श्वदंष्ट्रां बृहतिम् एरण्डं सपुनर्णवं यवान् कुलत्थान् कोलानि गुरुचिन्मदनानि च पलाशं कत्तृणं चैव स्नेहांशलवनानि च उदावर्ते विबन्धेषु युञ्जादास्तापनेषु च अत एव औषधगणात् सङ्कल्पम् अनुवासनं मारुतघ्नमिति प्रोक्ता संग्रहा पाञ्चकार्मिकाः तानि उपस्थितदोषाणां स्नेहस्वेदोपपादनैः पञ्चकर्माणि कुर्वित् मात्राकालौ विचारयन् मात्राकालाश्रययुक्ति सिद्धिर्युक्तौ प्रतिष्ठिता तिष्ठुत्यपरियुक्तिज्ञो द्रव्यज्ञानवतां सदा अत ऊर्ध्वं प्रवक्ष्यामि यवाघुर्विविधौषधाः विविधानां विकाराणां तत्साध्यानां निवृत्तये पिप्पली मूलचव्यचित्रकनागरैः यवागुर्दीपनीया स्यात् शूलग्नि च उपसादिता दधित्
ददित्थ बिल्वचांगेरी तक्रदा दाडिम साधिता पाचनी ग्राहिणी पेया सवाते पांचमूलिकी शाल परणी बाल बिल्वैः पृष्णी परण्याच साधिता दाडिमम्लाहिता पेया पित्तश्लेष्मामाति सारिणां पयस्सरदोदकेच्छागे रीबेरोत्पलनागरैः पेया रक्तातिसारग्नि पृष्णी परण्याच साधिता दद्यात् सातिविषां पेयां सामे साम्लां सनागरां श्वदंष्टकण्टकारिभ्याम् उत्तरकृच्छेस्तपाणितं विडङ्गि पिप्पलिमूलशिग्रुभिर्मरिचेन च तक्रसिद्धाय वागुस्यात् क्रिमिग्नि स सुवर्चिका मृद्विका सारिवा लाज पिप्पली मधुनागरैः पिपासाग्निविषग्निञ्च सोमराजी विपाचिता सिद्धा वराह निर्यूहे यवागुर्बृहणिमता गवेदुकानां वृष्टानां कर्षणीया समाक्षिका सरपिष्मति बहुतिला स्नेहनी लवणान्विता कुशामलक निर्यूहे श्यामकानां विरुक्षणि दशमूलिश्रुता कासहिका श्वासकफापः यमके मदिरा सिद्धा पक्वाशय रुचापः शाखेर्मांसस्तिलर्मांशैः सिद्धा वर्चो निरस्यति जाम्रवामस्ति दधित्ताम्लबिल्वैः साङ्ग्रहिकीमता क्षारचित्रकहिङ्गु अम्लवेतसेर्भेदिनीमता अभया पिप्पलिमूलविश्वैर्वातानुलोमनि तक्रसिद्धा यवागो स्यात् घृतव्यापत्तिनाशिनी तैलव्यापत्तिशस्ता स्यात् तक्रपिन्याकसाधिता गव्यमांसरसैः साम्ला विषम ज्वरनाशिनी कंठ्या यवानां यमके पिप्पल्यामलकैः श्रुतः ताम्रचूडरसे सिद्धा रेतो मार्गरुजापः सामा समाशुविदला पृष्या घृतक्षिरोपसादिता उपोदिका दधिभ्यान्तु सिद्धा मदविनाशिनी क्षुधं हन्यादपामार्ग क्षीरगोधारसैश्रुतः तत्र श्लोकाः अष्टविंशतिरिति एता यवाग्वा परिकीर्तिताः पञ्चकर्माणि च श्रित्या प्रोक्तो भविष्यज्ञसङ्ग्रहाः पूर्वं मूलफलज्ञान हेतोरुक्तं यदौषधं पञ्चकर्माश्रज्ञान हेतोस्तत्कीर्तितं पुनः स्मृतिमान् हेतुर्युक्तिज्ञो जितात्मा प्रतिपत्तिमान् भिषक औषधसंयोगैश्चिकित्सां कर्तुमर्हति इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने अपामार्गतण्डुल्यो नाम द्वितीयोऽध्यायः। तृतीयोऽध्याय अर्थात आरग्वधियम अध्यायं व्याख्यास्यामः इति स्मः भगवान् अत्रेयः आरग्वदास एड्गजाकरञ्जो वासा गुडुचि मदनं हरिद्रे शाहवासुरः बाखदिरो धवश्चर निम्बो विडङ्गं करवीरकत्वक् ग्रन्थिश्चभोर्जो लशुनाशिरिषा सलोमशो गुग्गुलकृष्णगन्धे फणिज्जको वत्सक सप्तपर्णो पीलूनि कुष्ठं सुमनः प्रवालः वचाहरेणुस्त्रिपुता निकुम्भो भल्लातकं गैरिकमञ्जनञ्च मनःशिलाले गृहधूम एला काशी सलोध्रार्जुनमुस्तसर्जाः इत्यर्थुपैर्विहिता षडेते गोपित्तपीता पुनरेव पिष्टः सिद्धा परं सरस्वतैलयुक्ता चूर्णप्रदेहा विषजा प्रयोज्यः कुष्ठानि कृच्छ्राणि नवं किलासं सुरेश लुप्तं किटिवं सद्दद्रु भगन्धरैषांस्य पचिं सपामं हन्युः प्रयोक्तास्त्वच्चिरात् नराणाम् कुष्ठं हरिद्रे सुरसंपटोलं निम्बाशश्वगन्धे सुरदारुशिग्रु ससर्षपं तुम्बुरुधान्यवन्यं चण्डाञ्च चूर्णानि समानि कुर्यात् तैलस्तक्रपिष्टैः प्रथमं शरीरं तैलाक्तम् उद्वर्तयितुं यते तैनास्यकण्डुपिडकासकोटा कुष्ठानि शोभाश्रमं व्रजन्ति कुष्ठामृता संकटंकटेरी काशीस कंपिल्लकमुस्तलोद्रः सगैन्दिकं सर्जरसो विडङ्गं मनःशीलाले करवीरत्वक्तैलाक्तगात्रस्य कृतानि चूर्णयुक्तानि दद्यादवचूर्णार्थं ददृक्सकण्डुकिटिवाणि पामा विचर्चिका चैव तथेति शान्तिं मनःशीलाले मरिचानि तैलमार्कं पया कुष्ठहरं प्रदेहा तुत्थं विडङ्गं मरिचानि कुष्ठं लोध्रञ्च तद्वत्समनःशीलं स्यात् रसाञ्जनं प्रपुनाडबीजयुक्तं कपित्थस्य रसेन लेपाः करञ्जबीजेड्गजाः सकुष्ठं गोमूत्रपिष्टञ्च परप्रदेहा उभे हरिद्रे कुटजस्य बीजं करञ्जबीजं सुमनः प्रवालान् त्वचं समाध्यां हयमारकस्य लेपं तिलाक्षारयुतं विदध्यात् मनःशीलात् कुटजात् सकुष्ठात् सलोमशा स एड्गजाः करञ्जाः ग्रन्थिश्च भोजरिः करवीरमूलं चूर्णानि साध्यानि तुषोदकेन पलाशनिर्दाहरसेन चापि करुषोद्धृतान्याहणकसंमितेन दर्विप्रलेपं प्रवदन्ति लेपमेतं परं कुष्ठनिसूदनाः पर्णानि पिष्ट्वा चतुरङ्गस्य तक्रेण पर्णान्यथ काकमाच्चाः तैलाक्तगात्रस्य नरस्य कुष्ठानि उद्वर्तयेते श्वहणच्छदैश्चर कोलं कुलत्थासुरदारुरास्ना माश अतसी तैलफलानि कुष्ठं वचाशता वा यवचूर्णम् अम्लम् उष्णानि वातायम्यैनां प्रदेहा अनुपमत्स्यामिष वेस्वारहि वृष्णैः प्रदयः पवनापः स्यात् स्नेहे चतुर्भिर्दशमूलमिश्रै गन्धौषधीश्च अनिलाः प्रदेयः तक्रेण युक्तं यवचूर्णम् उष्णं सक्षारम् अर्तिं जठरे निहन्यात् कुष्ठं शताब्दां सवचां यवानां चूर्णं स तैलम् अम्लम् उशन्ति वाते उभे शताब्दे मधुकं मधुकं बलाप्रियालं च कशेरुकञ्च घृतं विदारी च स्थितोपलाञ्च कुर्यात् प्रदेहं पवने सरक्ते रास्ना गुडुचि मधुकं बले द्वे सजीवकं सरषभकं पयश्च घृतं च सिद्धं मधुशेषयुक्तं रक्तानिलार्ति प्रणुदेत प्रदेहा वाते सरक्ते सघृतं प्रदेहो गोधूमचूर्णं चगलिपयश्च
नतोत्पलं चन्दनकुष्ठयुक्तं शिरोरुजायां सघृतं प्रदेहा प्रपौण्ड्रिकं सुरदारुकुष्ठं यष्ट्यामेलां कमलोत्पले च शिरोरुजायां सघृता प्रदेयो लोहेर का पद्मक चोर कैश्चिरास्ना हरिद्रे नलदम शताब्दे द्वे देवदारुणी स्थितोपला च जीवन्ति मूलं सघृतं सतैरमालेपनं पार्श्वरुजासु कोष्णं शैवाल पद्मोत्पल बेत्रतुंग प्रपौण्डरिकान्य मृणाल लोध्रं प्रियंगु काले कालेयकचन्दनानि निर्वापणास्यात् सघृता प्रदेहा सीता लता वेतस पद्मकानि यष्ट्यावम इंद्रे नलिनानि धूर्वा यवासमूलं कुशकाशयोश्च निर्वापणः स्याञ्चलम् एरका च शैलेयम् एला गुरुणि सकुष्टे चण्डान्नतं त्वक्सुरदारुरास्ना शीतं निहन्यादचिरात् प्रदेहो विषं शिरिषस्तु स सिन्धुवारः शिरीशलामज्ज हेमलोध्रे स्वग्दोष संवेशं स्वेदहरः प्रकर्षः पत्राम्बुलोध्राभयचन्दनानि शरीरदौर्गन्ध्यहरः प्रदेयः तत्र श्लोकः इहा त्रिजा सिद्धत्तवान् उवाच द्वात्रिंशत् सिद्धमहर्षि पूज्यः चूर्णप्रदेहान् विविधामयघ्ना ना आरग्वदीये जगतो हितार्थम् इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने आरग्वदीनां तृतीयोऽध्यायः षड्विरेचन शताश्रुत्यम् अध्यायं व्याख्यास्यामः इति स्मः भगवानतेः इह खलु षड्विरेचन शतानि भवन्ति षड्विरेचनाश्रयः पञ्चकषाययोनयः पञ्चविधं कषायकल्पं पञ्चाशतमहाकषायः पञ्चकषायशतानि इति संग्रहः षड्विरेचन शतानि इति यदुक्तं तदिह संग्रहेण उदाहृत्य विस्तरेण कल्पोपनिषदि व्याख्यास्यामः तत्र त्रयस्त्रिंशत् योगशतं प्रणीतुं फलेषु एकोनचत्वारिंशत् जीमूतकेषु योगाः पञ्चचत्वारिंशत् इक्ष्वाकुषु धामार्गवः षष्टिता भवति योगयुक्तः कूटजस्तु अष्टादशदा योगमेति कृतवेदनं षष्टिता भवति योगयुक्तं श्यामात्रिभूत योगशतं प्रणीतं दशापारे चत्र भवन्ति योगाः चतुरङ्गुलो द्वादशदा योगमेति लोध्रं विधौ षोडश योगयुक्तं महावृक्षो भवति विंशति योगयुक्ताः एकोनचत्वारिंशत् सप्तलशङ्खिन्योर्योगाः अष्टचत्वारिंशत् दन्ति द्रवन्त्यो इति षड्विरेचनशतानि षड्विरेचनाश्रया इति क्षीरमूलत्वक्पत्रपुष्पफलानि इति पञ्चकषायानि इति मधुरकषायो अम्लकषायः कटुकषायः कषायश्च इति तन्त्रे संज्ञा पंचविधम कषाय कल्पनमिति तद यथा स्वरसा कल्का श्रुता शिता फांटा कषाय इति यंत्र निष्पीडिता द्रव्यादरसः स्वरस उच्यते यः पिण्डोरसपिष्टानां स कल्का परिकीरिता वह्नोत्पतितं द्रव्यं श्रुतम् आहुश्चिकित्सकाः द्रव्यादापोथितात्तोये प्रतप्ते निशि संस्थितात् कषायो यो अभिनिर्याति स श्वीता समुदाहृताः क्षिप्तमोष्णत्वये मृदितं तत् फाण्टं परिकीर्तं तेषां यथा पूर्वं बलाधिक्यम् अतः कषाय कल्पना व्याध्यातुर्बलापेक्षुनि न तु एवं खलु सर्वाणि सर्वत्रोपयोगानि भवन्ति पंचाशत् महाकषाय इति यदुक्तं तद् अनुव्याख्यास्यामः तद्यथा जीवनीयो बृहणीयो लेखनीयो भेदनीय संधानीय दीपनीय इति षटकाः कषायवर्गाः बल्यो वर्ण्यः कंठ्यो रुद्य इति चतुष्काः कषायवर्गाः तृप्तिघ्नो अर्शोघ्नो कुष्ठघ्नः कंडुघ्नः कृमिघ्नः विषघ्नः इति षट्काः कषायवर्गाः स्तन्यजननः स्तन्यशोधनः शुक्रजननः शुक्रशोधनः इति चतुष्काः कषायवर्गाः स्नेहोपगः स्वेदोपगो वमनोपगो विरेचनोपग अस्तापनोपगो अनुवासनोपगः शिरो विरेचनोपग इति सप्तकाः कषायवर्गाः छर्दि निग्रहण तृष्णा निग्रहणो खिक्का निग्रहण इति त्रिकाः कषायवर्गाः पुरुष संग्रहणीयः पुरुष विरजनीयो मूत्र संग्रहणीयो मूत्र विरेचनीयो मूत्र विरेचनीय इति पंचकाः कषायवर्गाः कासहरा श्वासहरा शोथहरो ज्वरहरा श्रमहरा इति पंचकाः कषायवर्गाः दाह प्रशमनः शीत प्रशमनः उदर्द प्रशमनो अंगमर्द प्रशमनः शूल प्रशमन इति पंचकाः कषायवर्गाः शोणित स्थापनो वेदना स्थापनः संज्ञा स्थापनः प्रजा स्थापनो वय स्थापना इति पंचकाः कषायवर्गाः इति पञ्चाशत् महाकषाय महतांच कषायानां लक्षण उदाहरणार्थं व्याख्याता भवन्ति तेषाम् एकैकम् अस्मिन् महाकषाये दशदशावयविकान् कषाय अनुव्याख्यास्यामः तानि एव पञ्चकषायशतानि भवन्ति तद्यथा जीवकर्षको मेधा महामेधा काकोली क्षकाकोली मुद्गपर्णी माशपर्णियो जीवन्ति मधुकम् इति दशेमानि जीवन्यानि भवन्ति शीर्णी राजक्षवकश्वगन्धा काकोली क्षीरकाकोली वाट्यायन निबद्रोदनी भारद्वाज्य पयस्य ऋष्यगन्धा इति दशेमानि बृंहणीयानि भवन्ति मुस्तकुष्ठ हरिद्रा दारु हरिद्रा बचा अतिविषा कटुरोहिणी चित्रक चीरबिल्व हेमवत्य इति दशेमानि लेखनीयानि भवन्ति सुवहाकोरबुक अग्निमुखी चित्रा चित्रक चीरबिल्व शंखिनी शकुलादनी स्वर्णक्षुरण्येति दशेमानि भेदनीयानि भवन्ति मधुक मधुपर्णी पृष्णिपर्णी अम्बष्टिका समंगा मोचरसा धातकी लोद्र प्रियंगु कटफलानि दशेमानि संधानीयानि भवन्ति पिप्पली पिप्पलीमूल
चव्य चित्रक शृंगवेर अम्लवेतस मरीच अजमोदा भल्लातकास्ति हिंगु निर्यासा इति दशेमानि दीपनीयानि भवन्ति इति षट्कः कषायवर्गः ऐन्द्री ऋषभि अतिरसहृष्य प्रोक्ता पयस्याश्वगन्धा स्थिरा रोहिणी बलातिबला इति दशेमानि बल्यानि भवन्ति चन्दन तुंग पद्म कौशिर मधुक मंजिष्ठा सारिवा पयस्या सीतालता इति दशेमानि वर्ण्यानि भवन्ति सारि इक्षु मूलक मोदक पिप्पली द्राक्षा विदारी कैटर्य हंसपादी बृहती कंठकारिका इति दशेमानि कंठानि भवन्ति आम्राम्रातक लिकुच करमर्द वृक्षाम्लाम्लवेतस कुवल बदर दाडिम मातुलंगानि इति दशेमानि रुद्यानि भवन्ति इति चतुष्कः कषायवर्गः नागर चव्य चित्रक बिडंग मुर्वा गुडुचि बचामुस्त पिप्पली पटोलानि इति दशेमानि तृप्तिज्ञानि भवन्ति कुटज बिल्व चित्रक नागराति विषाभया धन्मयासक दारु हरिद्रा वचा चव्यानि इति दशेमानि अर्शोग्नानि भवन्ति खदिर अभया अमलक हरिद्रा आरुष्कर सप्तपर्णा आरग वध करवीर बिडंग जाति प्रबला इति दशेमानि कुष्ठज्ञानि भवन्ति चन्दन नलद कृतमाल नक्तमाल निम्ब कुटज सर्षप मधुक दारु हरिद्रा मुस्तानि इति दशेमानि कंडुघ्नानि भवन्ति अक्षय मरीच गंडीर केबुक बिडंग निर्गुंडी किनिहि स्वदंष्टा आशुपर्णि काकुपर्णिका इति दशेमानि त्रिविघ्नानि भवन्ति हरिद्रा मंजिष्ठा सुहा सूक्ष्म एला पालिन्दी चन्दन कतक शिरीष सिन्धुवार श्लेष्मातका इति दशेमानि विषग्नानि भवन्ति इति षड्गः कषायवर्गः वीरणशाली षष्टिक इक्षुवालिका दर्भ कुशकाश गुन्द्र उत्कट तृणमूलानि इति दशेमानि स्तन्यजननानि भवन्ति पाठामौषध सूरदारु मुस्तामुर्वा गुळुचि वत्सक फलकिरात तिक्त कटुरोहिणी सारिवा इति दशेमानि स्तन्यशोधनानि भवन्ति जीवक ऋषभक काकोली क्षीर काकोली मुद्गपर्णि माशपर्णि मेधा वृद्धरुहा जटिला कुलिंगा इति दशेमानि शुक्रजननानि भवन्ति कुष्ठ एलवालुक कटफल समुद्र फेन कदंब निर्यास इक्षुकांड इक्षुरस वसुक उशिराणि इति दशेमानि शुक्रशोधनानि भवन्ति इति चतुष्कः कषायवर्गः मृद्विका मधुक मधुपर्णि मेधा बिदारी काकोली क्षीर काकोली जीवक जीवन्ति शालपर्ण्यः इति दशेमानि स्नेहोपगानि भवन्ति शोभाञ्जनक एरण्डा अर्क वृश्चिर पुनर्नवा यवतील कुलत्थ माशबदराणि इति दशेमानि स्वेदोपगानि भवन्ति मधु मधुक कोविदार कर्बुदार नीप विदुल बिंबी क्षणपुष्पी सदा पुष्पा प्रत्येक पुष्पा इति दशेमानि बमनोपगानि भवन्ति द्राक्षा काश्मर्य परुषक अभया अमलक बिभीतक कुवल बदर करकंदु पिलूण इति दशेमानि विरेचनोपगानि भवन्ति त्रिवृत बिल्व पिप्पली कुष्ठ सर्षप वचा वत्सक फल शतपुष्पा मधुक मदन फलानि इति दशेमानि आस्थापनोपगानि भवन्ति रास्नासुर दारु बिल्व मदन शतपुष्पा वृश्चिर पुनर्नवा स्वदंष्टा अग्निमंथ शोणाका इति दशेमानि अनुवासनोपगानि भवन्ति ज्योतिष्मती क्षवक मरीच पिप्पली बिडंग शिग्रु सर्षप अपामार्ग स्तंदुल श्वेता महाश्वेता इति दशेमानि शिरोविरेचनोपगानि भवन्ति इति सप्तकः कषायवर्गः जम्बाम्र पल्लव मातुलंग अम्ल बदर दाडिम यव षष्टि कोशे उशिर मृल्लाजा इति दशेमानि छर्दि निग्रहणानि भवन्ति नागर धन्वय वासक मुस्त परपटक चंदन किरात तिक्त गुडुचि रिबेर धान्यक पटोलानि इति दशेमानि तृष्णा निग्रहाणि भवन्ति षटि पुष्कर मूल बदर बीज कंटकारी बृहति वृक्ष रुहाभया पिप्पली दुरालभा कुलिर शृंग्या इति दशेमानि का निग्रहाणि भवन्ति इति त्रिकः कषायवर्गः प्रियंगु अनंता ताम्रास्ति कट्वंग लोध्र मोचरस समंगा धातकी पुष्प पद्मा पद्मक केशराणि इति दशेमानि पुरुष संग्रहणीयानि भवन्ति जम्बू शल्लकी कच्छुरा मधुक शाल्मली श्रीवेष्टक भृष्ट मृत्पयस्योत्पल तिलकणा इति दशेमानि पुरुष विरजनीयानि भवन्ति जम्ब्राम्ल प्लक्ष वटकपीतनो औदुम्बराश्वत्थ भल्लातकश्मन्तक सोमवल्का इति दशेमानि मूत्र संग्रहणीयानि भवन्ति पद्मोत्पल नलिन कुमुद सौगंधिक पुंडरीक शतपत्र मधुक प्रियंगू धातकी पुष्पाणि इति दशेमानि मूत्र विरजनीयानि भवन्ति वृक्षादनिष्वदंष्टा वसुक वशिर पाषाण भेद दर्भ कुशकाश कुन्द्रेत्कट्टमूलानि इति दशेमानि मूत्र विरेचनीयानि भवन्ति इति पंचकः कषायवर्गः द्राक्षा अभया अमलक पिप्पली दुरालभा शृंगी कंटकारी का वृश्चिर पुनर्नवा तामलके इति दशेमानि कासहराणि भवन्ति षटि पुष्कर मूलाम्ल बेतसेला हिंगु अगरु सुर सातामलकी जीवन्ति चंडा इति दशेमानि श्वासहराणि भवन्ति पाटाला अग्निमंत शोणाक बिल्व काश्मर्य कंटकारिका बृहति शालपर्णि कृष्णिपर्णि मोक्षुरका इति दशेमानि श्वयतुहराणि भवन्ति सारिवा शर्करा पाठा मंजिष्ठा द्राक्षा
पीलू परुषक अभय अमलक बिभितकानि इति दशमानि ज्वरहराणि भवन्ति द्राक्षा खर्जूर प्रियाल बदर दाडिम फल्गु परुषक इक्षु यवषष्टिका इति दशमानि श्रमहराणि भवन्ति इति पञ्चकः कषायवर्गः लाजा चन्दन काश्मर्य फल मधुक शर्करा नीलोत्पलो क्षीरसारिवा गुडुचि रिबेराणि दशमानि 10 पश्मनानि भवन्ति तगर अगुरु धान्यक शृङ्गबेर भूतिक वचा कंटकाय अग्निमन्थ शोणाक पिप्पल्या इति दशमानि शीतपश्मनानि भवन्ति तिन्दुक प्रियाल बदर खदिर कदर सप्तपर्णाश्वकर्णा अर्जुन इरमेदा इति दशमानि उदर्दप्रशमनानि भवन्ति बिदारि गन्धा पृष्णिपर्णि बृहति कंटकारिक एरण्ड काकोली चन्दन उशिर एला मधुकानि इति दशमानि अंगमर्दप्रशमनानि भवन्ति पिप्पली पिप्पली मूल चव्य चित्रक शृंग बेर मरीच अजमोदा अजगन्धा अजाजी गंडीरा इति दशमानि शूलप्रशमनानि भवन्ति इति पञ्चकः कषायवर्गः मधु मधुक रुधिर मोच रस मृत कपाल लोद्र गैरिक प्रियंगु शर्करा लाजा इति दशमानि शोणित स्थापनानि भवन्ति शाल कटफल कदंब पद्मक तुम्ब मोच रस शिरीष बंजुल एल्वालुकाशुका इति दशमानि वेदना स्थापनानि भवन्ति हिंगु कैटर्य मेधा वचा चोरक वयस्था गोलोमी जटिला पलंकषा अशोक रोहिण्या इति दशमानि संज्ञा स्थापनानि भवन्ति ऐन्द्री ब्राह्मी शतवीर्या सहस्रवीर्या मोघा व्यथा शिवा अरिष्टा वाट्यपुष्पी विश्वक्सेन कांता इति दशमानि प्रजास्थापनानि भवन्ति अमृताभया धात्री मुक्ता श्वेता जीवन्ती अतिरसा मण्डूकपर्णी स्थिरा पुनर्वा इति दशमानि भयास्थापनानि भवन्ति इति पञ्चकः कषायवर्गः इति पञ्चकषायशतानि अभिसमस्य 50 महाकषाया महताञ्च कषायाणां लक्षण उदाहरणार्थं व्याख्याता भवन्ति न हि विस्तरस्य प्रमाणम् अस्ति न च अपि अतिसंक्षेपो अल्पबुद्धीनां सामर्थ्याय उपकल्पते तस्माद् अनतिसंक्षेपेण अनतिविस्तरेण चोपदिष्टाः एतावन्तो हि अलम् अल्पबुद्धीनां व्यवहाराय बुद्धिमताञ्च स्वलक्षण अनुमान युक्ति कुशल नाम अनुक्तार्थ ज्ञानयेति एवं वादिनं भगवन्तम् आत्रेयम् अग्निवेश उवाच न एतानि भगवान् पञ्चकषायशतानि पूर्यन्ते तानि हि एव आतङ्क उपप्लवन्ते तेषु महाकषायष्वीति तमुवाच भगवान् आत्रेयः न एतद् एवं बुद्धिमता द्रष्टव्यम् अग्निवेश एकोऽपि हि अनेकां संज्ञां लभते कार्यान्तराणि कुर्वन् तद्यथा पुरुषो बहुनां कर्मणां करणे समर्थो भवन्ति स यद्यत् कर्म करोति तस्य कर्मणः कर्तुकरणकार्ये सम्प्रयुक्तं तत्तद्गौणं नाम विशेषं प्राप्नोति तद्वत् औषधद्रव्यमपि द्रष्टव्यं यदि च एकमेव किञ्चित् द्रव्यम् आसादयामास्तथा गुणयुक्तं यत् सर्वकर्मणां करणे समर्थं स्यात् कस्ततो अन्यद् इच्छेत् उपधारयितुम् उपदेष्टुं वा शिष्येभ्य इति तत्र श्लोकः यतो यावन्ति ये द्रव्यैर्विरेचन शतानि षट् उक्तानि संग्रहेण इह तथैवेषां षडाश्रयः रसा लवणा वर्जाश्रकषाय इति संज्ञिताः तस्मात् पञ्चविधा योनिः कषायाणाम् उदाहृता तथा कल्पनम् अपि येषाम् उक्तं पञ्चविधं पुनः महताञ्च कषायाणां 50 परिकीर्तिता पञ्चचपि कषायाणां शतानि उक्तानि भागशाः लक्षणार्थं प्रमाणं हि विस्तरस्य न विद्यते न च अलम अतिसंक्षेपाः सामर्थ्ये उपकल्पते अल्पबुद्धेरयं तस्मात् न अतिसंक्षेपविस्तरः मंदानां व्यवहाराय बुधानां बुद्धिवृद्धये 50 को हि अयं वर्गाः कषायाणाम् उदाहृताः तेषां कर्मसु बाह्येषु योगम् अभ्यन्तरेषु च संयोगञ्च प्रयोगञ्च यो वेद स भिषक्पराः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने षड्विरेचन शताश्रितयो नाम 4 अध्यायः। इस तरह से हमारा बेशक चतुष्क पूर्ण होता है चरक पारायण में और इसके बाद हम फिर से संपूर्ण पूर्ति के लिए आतुर रक्षा स्तोत्र का पठन करेंगे। कृत्याणां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यतां नागा पिशाच गन्धर्वा पितरो यक्ष राक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याग्नन्तु तान् सदा पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तुनिवासाश्च पान्तु त्वान् ते नमस्कृताः पान्तु त्वान् मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्रैव नद्यश्च सर्वाः सर्वे च सागराः अग्निरक्षतु ते जिह्वा प्राणान् वायुस्तथैव च सोमव्यानन् अपानं ते पर्जन्याभिरक्षतु प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षु सूर्य दिश श्रोत्रे चन्द्रमा पातु ते मनः नक्षत्राणि सदा रूपं छायां पान्तु निशास्तवरेतस्वप्यायन्त्यापो रोमाणि ओषधयस्तथा आकाशं खानि ते पान्तु देहं तव वसुन्धरा वैश्वानरः शिरः पातु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवो एता देहे विशेषेण तव नित्या हि देवताः एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि।